अथ 14 सर्गः। सर्वे ते त्वरितम् गत्वा किष्किन्धाम् वालिनः पुरीम् वृक्षैरात्मानमावृत्य व्यतिष्ठन् गहने वने विसार्य सर्वतो दृष्टिम् कानने काननप्रियः सुग्रीवो विपुलग्रीवः क्रोधमाहारयद्भृशम् ततस्तु निनदम् घोरम् कृत्वा युद्धाय चाह्वयत् परिवारैः परिवृतो नादैर्भिन्दन्निवाम्बरम् गर्जन्निव महामेघो वायुवेगपुरःसरः अथ बालार्कसदृशो धृप्तसिंहगतिस्ततः दृष्ट्वा रामम् क्रियादक्षम् सुग्रीवो वाक्यमब्रवीत् हरिवागुरया व्याप्ताम् तप्तकाञ्चनतोरणाम् प्राप्तास्मध्वजयन्त्राढ्याम् किष्किन्धाम् वालिनः पुरीम् प्रतिज्ञाया कृता वीरत्वया वालिवधे पुरा सफलाम् कुरुताम् क्षिप्रम् लताम् काल इवागतः एवमुक्तस्तु धर्मात्मा सुग्रीवेण स राघवः तमेवोवाच वचनम् सुग्रीवम् शत्रुसूदनः कृताभिज्ञानचिह्नस्तमनया गजसाह्वया लक्ष्मणेन समुत्पाट्य एषा कण्ठे कृता तव शोभसेऽप्यधिकम् वीरलतया कण्ठसक्तया विपरीत इवाकाशे सूर्यो नक्षत्रमालया अद्य वालिसमुत्थन्ते भयम् वैरम् च वानरा एकेनाहम् प्रमोक्ष्यामि बाणमोक्षेण संयुगे मम दर्शय सुग्रीव वैरिणम् भ्रातृरूपिणम् वाली विनिहतो यावद्वने पांसु चेष्टते यदि दृष्टिपथम् प्राप्तो जीवन् स विनिवर्तते ततो दोषेण मागच्छेत् सद्यो गर्हेच्च माम् भवान् प्रत्यक्षम् सप्तते साला मया बाणेन दारिताः तेनावेहि बलेनाद्य वालिनम् निहतम् रणे अमृतम् नोक्तपूर्वम् मे चिरम् कृच्छ्रेऽपि तिष्ठता धर्मलोभपरीतेन न च वक्ष्ये कथञ्चन सफलाम् च करिष्यामि प्रतिज्ञाम् जहि सम्भ्रमम् प्रसूतम् कलमक्षेत्रम् वर्षेणेव शतक्रतुः तदाह्वाननिमित्तम् च वालिनो हेममालिनः सुग्रीवकुरुतम् शब्दम् निष्पतेद्येन वानरः जितकाशी जयश्लाघी त्वया चाधर्षितः पुरात् निष्पतिष्यत्यसङ्गेन वाली सप्रियसंयुगः रिपूणाम् धर्षितम् श्रुत्वा मर्षयन्ति न संयुगे जानन्तस्तु स्वकम् वीर्यम् स्त्रीसमक्षम् विशेषतः स तु रामवचः श्रुत्वा सुग्रीवो हेमपिङ्गलः ननर्दक्रूरनादेन विनिर्भिन्दन्निवाम्बरम् तत्र शब्देन वित्रस्ता गावो यान्ति हतप्रभाः राजदोषपरामृष्टाः कुलस्त्रिय इवाकुलाः द्रवन्ति च मृगाः शीघ्रम् भग्ना इव रणे हयाः पतन्ति च खगा भूमौ क्षीणपुण्या इव ग्रहाः ततः स जीमूतकृतप्रणादो नादम् ह्यमुञ्जत्वरया प्रतीतः सूर्यात्मजः शौर्यविवृद्धतेजाः सरित्पतिर्वानिलचञ्चलोर्मिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 14 सर्गः।